श्री गोमन्त्रपाठः बहुले समंगे ह्यकुतो भये च क्षेमे च सख्येव हि भूयसे च यथा पुरा ब्रह्मपुरे सवत्सा शतक्रतुर्वज्रधरस्य यज्ञे भूयाश्च या विष्णुपदे स्थिताया विभावसोश्चापि पथे स्थिताया देवाश्च सर्वे सह नारदेन प्रकुर्वते सर्वसहेति नाम मन्त्रेणैतेन विवन्देत यो वै विमोच्यते पापकृतेन कर्मणा लोकान् वाप्नोति पुरन्दरस्य गवां फलं चन्द्रमसो द्युतिं च एतं हि मन्त्रं त्रिदशाभिजुष्टं पठेत य पार्वसु गोष्ठमध्ये न तस्य पापं न भयं न शोकः सहस्रनेत्रस्य च याति लोकम्। इति गोमन्त्रपाठः।